ചേച്ചി കിട്ടിയല്ലേ ചേച്ചി പൂണ്ടായില്ലേ അതിട്ടോളൂ ചേച്ചി ചേച്ചിയുടെ എടുക്കാം മാല വെച്ചോ യൂട്യൂബ് ചേച്ചിയുടെ എടുക്കാം ചേച്ചി വരണ്ടേ നിക്ക് നിക്ക് ഫോട്ടോ ആ പായസത്തിന്റെ ചേച്ചി വരുമോ ഒരു ഫോട്ടോ ചേച്ചി ആ ഫോട്ടോ ഒക്കെ കണ്ടിയാരെടുത്തേ ചേച്ചി महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुब्रह्मा गुरुर्विष्णु गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नमः सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् സാരം തെളിഞ്ഞൊരു നവീന പുരാണരത്നം ചേരാം ധരിച്ചിരു കൗസ്തുഭൂഷണന്നു ചേരും പദത്തിലത് ഭാഗ്യം ഗോവിന്ദ ഗോവിന്ദ ഓം സച്ചൈയോനാഗ്രീമവേ ഗാതും യജ്ഞായ ഗാതും യജ്ഞപദയേ ദൈവീ സ്വസ്തിരസ്തു നഃ സ്വസ്തിർമാനുഷേഭ്യഃ ഊർധ്വം ജിഗാതു ഭേഷജം शन्नो अस्तु विवदे शं चतुष्पदे ॐ
पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यधिष्ठशाङ्गुलम् पुरुष एवैरकं सर्वं यद्भूतं यच्च भव्यम् उदाहृतत्वशेषानः यदन्येनाधिरोहति एतावानस्य महिमा अतो जायादुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वभूतैर्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामः शासनाशनेनापि तस्माद् विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमदन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मकिंस्मशरद्धविः सप्तास्यासन् परितयः त्रिसप्तसमिधः कृताः देवा यज्ञन्दन्नानाः अबध्नन् पुरुषं पशुम् तयज्ञं बर्हिषि प्रौषन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मात् यज्ञाः सर्वभूतः सम्प्रतं वृषराज्यम् पशुसुस्ताचक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञाः सर्वभूतः ऋजसामानि जज्जिरे छन्दांसि जज्जिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वाः जायन्त ये शोभया ततः गावो हजज्जिरे तस्मात् जादातजावयः यत्पुरुषं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्य कौ बाहू उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यदैष्यः पद्मागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णो समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदागमेदं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचिन्त्य धीरः नामानि कृत्वा विवदन्यदासे दाता पुरस्साद्य मुदा जहार शक्रप्रविद्वान् प्रतिशश्च तस्सः तमेवं विद्वान् अमृत इह भवति
नान्यपन्थायनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि कर्माणि प्रथमान्यासन् देहनागं महिमान सजन्ते यत्र पूर्वे साध्या सन्ति देवाः ॐ शान्ति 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 भगवते वासुदेवाय ॐ श्रीकृष्ण परमात्मने नमः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् शङ्खचक्रं सकीलकुण्डलं सकीलवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभश्रियं नमामि विष्णुं शिरसा चतुर्भुजम् ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतकृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षरदेव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणोर्भूतादिर्निविजव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो दाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पृष्टः स्तविष्टस्तविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोकिताक्षप्रदर्दनः प्रबुधस्त्रियगुद्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्ववेदा प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिश्रितः वसुर्वसुमना सत्यः समात्मा संयतः समः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषुजिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्वानुर्विश्वसेनो जनार्दनः वेदो वेदविदभ्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षकृताकृतः चतुरात्मा चतुर्व्यूहः चतुर्दंश्चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदाधिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः श्रुतिरूर्जितः अधीन्द्रसङ्ग्रहः सर्गो दृढात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अधीन्द्रियो महामायो महोत्साहो महाबलः
महाबुद्धिर्महावीर्यो महाशक्तिर्महाधृतिः अनिर्देशबहुश्रीमानमेयात्मा महाधृतिः महेश्वासो महीभर्ता श्रीनिवासः सदाङ्गतिः अनिरुद्धसुरानन्दो गोविन्दो गोपिकाम्पतिः परिचिरमनोहंसः सुवर्णो भुजगोत्तमः हिरण्यनाभसुतः पद्मनाभः प्रजापतिः अमृत्यु सर्वदिक्सिंहः सन्धाता सद्भिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्यपराक्रमः निमिषो निमिषस्वगी वाचस्पतिरुदारधिः अग्रणीर्यामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवर्तात्मा संवृतः संक्रमर्दनः अहः संवर्तनो वह्निरनिरो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जनो नारायणो नरः असंख्ययो प्रणेयात्मा विशिष्टः शिष्टकृच्युतिः सिद्धार्था सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषागी वृषभो विष्णुर्वृषभर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः शिखविष्टप्रकाशनः ओजस्तेजो द्विविधरः प्रकाशात्मा प्रतापनः धृतस्पष्टाक्षरो मन्त्रः चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः औषधं जगदस्तेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनः पावनो नरः कामः कामकृत्कान्तः कामकामप्रदः प्रभुः युगादियुगावर्तो नैकमायो महाशनः अदृशो व्यक्तरूपश्च सहस्रदिनन्ददिः शिष्टो विशिष्टशिष्टेष्ट शिखण्डी नभुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतिहः प्राणः प्राणदो वासवानुजः अवानिधिरधिष्ठानः अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरशौर्यजनेश्वरः अनुकूलशतावर्त पत्नी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भशरीरः महर्षिर्वृन्दात्मा महार्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्धरिः सर्वलक्षणलक्षण्यो लक्ष्मीकान्त समितिर्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवानमिदाशनः उद्भवक्षोभणो देव श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गगनो भुवः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परदीधरः स्पष्टः तुष्टपुष्टसुरेषणः रामो विरामो विरदो मार्गो नेयो नयो नयः वीरशक्तिमदान् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवप्रदुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरसौषधः सुदर्शनकालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो भूर्धर्मयोगो महामतः नक्षत्रनेमि नक्षत्री क्षमः क्षामसमीहनः यज्ञ इत्यो महेज्यस्य क्रतुसत्रं सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुहृदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः
स्वापनस्वशो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः व्यवस्थिनेमि सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवकृत्कुरुः उत्तरोगोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतकृद्भोक्ता कवीन्द्रो भूरिदक्षिणः सोमको मदः सोम कुरु सत्तमः विनयो जय सत्यसन्धो दाशार्हः सत्वदाम्पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्दात्मा महोदतिशयोदकः अजो महार्घस्वभाव्यो जिदामिह प्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः श्रीवत्सृजो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेण कनकाङ्गदिः गुह्यो गभीरो गहनो गुप्तशक्रगदाधरः वेदस्वाङ्गोजित कृष्णो दृढसङ्घर्षणोच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य स विष्णुर्यतिसत्तमः सुजन्वाखण्ड परशुर्दारुणो द्रविणप्रदः दिवसृक् सर्वदृक्व्यासो वाचस्पतिरयो निजः त्रिसामासामगः साम निर्वाणं भेषजं विष सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणः शुभाङ्गशान्तिदस्रष्टा कुमुदः कुवलेशयः गोपिको गोपतिर्भोक्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमदाम्बरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्कसदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिह्न संशयः उदीर्न सर्वतः चक्षुरनीशशाश्वतस्यः भूषयो भूषणो भूतिर्विशोगशोकनाशनः अर्चिष्मानच्चिदकुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरता प्रद्युम्नो मितविक्रमः कालनेमिनिहा वीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपाल कामी कान्तकृतातमः अनिर्देश्य बहुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजो महोरगः महाक्रतो महायज्वा महायज्ञो महाकविः सव्यः सवप्रियस्तोत्रं स्तुतिस्तोत्रारणप्रियः पूर्णपूरयिता पुण्य पुण्यकीर्तिरणामयः मनोजवस्तीर्थकरो वसुवेदा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाभविः सत्कृति सत्कृति सत्ता सद्बुद्धि सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेव सर्वासुदेवो नरः दर्पः दर्पदो दृप्तो दुर्दयोधा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकसमकमित्यत्तद्वदमयुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वियथा विषमशून्यो मृदाशीलचरश्चरः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदिक् सुमेधा मेधजोधन्य सत्यमेधाधराधरः तेजो वृषो दुहिधरः सर्वशस्त्रवृदाम्बरः प्रग्रहो निग्रहो वेदो नैकशृङ्गो गदाग्रजः चतुर्बाहुश्चतुर्व्यूहश्चतुर्व्यतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकवाक्
समावर्तो निवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारङ्गः सुनन्दुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दो रत्ननाभ सुलोचनः अर्को वाजसन शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महाकृतो महागतो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्जन्य पावनो निरः अमृताशो मृदवपु सर्वज्ञ सर्वतोमुखः सुरभ सुव्रत सिद्ध शत्रुजित् शत्रुरावणः न्यग्रोधुम्बरोषुष्टशाणुरान्धनिषूदनः सहसाची सप्तजिह्वा सप्तैधा सप्तवाहनः अमूल्यनगो जिह्यो भयकृद्भयनाशनः अनुग्रहकृतशूरो गुणगुणो महान् अभिर्धस्वस्य प्राप्तं शोभंशवर्धनः भारवृत्तहितो योगी योगीश सर्वकामतः आश्रमश्रवणक्षाम सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैलानमः अपराजित सर्वसहो नियमो यमः सत्त्वान् सात्विकः सत्य सत्य धर्मपरायणः अभिप्राय प्रिया कोट प्रियकृत्प्रीतिवर्धनः विहाय सर्वज्योति सुरुचिर्कुतभुग्विभो रविर्विलोचन सूर्य सवितारविलोचनः अनन्तो बुधभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्ण सदा मर्षि लोकाधिष्ठानमद्भुतः सनातनकविरव्ययः स्वस्तितः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्रकुण्डली चक्री विक्रमोदितशासनः शब्दाधिकः शब्दसः शिशिरः सर्वैकरः अक्रूरपेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीरवयः पुण्यश्रवणकीर्तनः उत्कारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो नन्दश्रीर्जितमन्युर्भयावहः चतुरश्लोकवीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो सुवीराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आदालनियोदाता पुष्पहासः प्रजागरः ऊर्ध्वकसत्पदाचार प्राणद प्रणव प्रणवः प्रमाणं प्राणनिलय प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजराधिकः पूर्वस्वस्तुस्तार सविता प्रविदामहः यज्ञो यज्ञपतिर्यज्ञो यज्ञाङ्गो यज्ञवाहनः यज्ञकृत्यज्ञकृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञादकृत्यज्ञदुःख्यमन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकीनन्दन स्रष्टा शिरीश पावनाशनः शङ्खवृन्दन्दकी चक्री शार्ङ्गधन्वागदाधरः प्रियदाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुध ॐ नमः इति वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गदीशाङ्गी शङ्गी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवो विरक्षतु राम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनामे पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सर्वत्र गोविन्द Hallelujah.
తిరిగి ధూళి మేనంటే ఇది వేడుక ఎంతో నీకు విడలేశ చూడలంత తిరిగి ధూళి మేనంటే ఇది వేడుక ఎంతో నీకు విడలేశ ఏడ కొళ్ళ ముగవేళ నెత్తి నీవట ఓడలింత చేతురా ఓ విఠలేశ ఏడ కొళ్ళ ముగవేళ నెత్తి నీవట ఓడలింత చేతురా ఓ విఠలేశ వెన్నలు సెలవినికారే విఠలేశ రుచి నవ్వేవు నాలి విఠలేశ వెన్నలు సెలవినికారే విఠలేశ విఠలేశ బుల్లెతలంటి ఎంటి గుల్లు మీద నిందనిదే వెల్లవిరాయ పనులు విఠలేశ బుల్లెతలంటి ఎంటి గుల్లు మీద నిందనిదే వెల్లవిరాయ పనులు విఠలేశ ఇల్లిదే పండలగిరి సుషి వెంకటాగిని పుల్లమలర నిలిచితివి ఓ విఠలేశ ఇల్లిదే పండలగిరి సుషి వెంకటాగిని పుల్లమలర నిలిచితివి ఓ విఠలేశ వెన్నలు సెలవినికారే విఠలేశ నన్ను చూచి నవ్వేవు నాలి విఠలేశ వెన్నలు సెలవినికారే విఠలేశ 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 విఠల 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 జయ గురు మారుత మందిరనాథ జయ జగదీశ హరే కృష్ణ జయ జగదీశ హరే జయ నవనీత హరే కృష్ణ కరుణీ చిత్తహరా జయ పాలయ దామోదర హరి తులసీ దామదరా కృష్ణ జయ జగదీశ హరే జయ జగదీశ హరే కృష్ణ జయ జగదీశ హరే జయ గురు మారుత మందిరనాథ జయ జగదీశ హరే కృష్ణ జయ జగదీశ హరే गोवर्धन धरणा कृष्ण गोपी जगरमणा कोमल पल्लव सुंदर चरणा कोकिल मधुवचना कृष्ण जय जगदीश हरे जय जगदीश हरे कृष्ण जय जगदीश हरे जय गुरु मारुत मंदिरनाथ जय जगदीश हरे कृष्ण जय जगदीश हरे नंद कुमार हरे
जगदीश हरे जय जगदीश हरे कृष्णा जय जगदीश हरे जय गुरु मारुत मंदिर नादा जय जगदीश हरे कृष्णा जय जगदीश हरे उदान भक्ति प्रिया कृष्णा वृंदावन रसिका प्रेमिका बाहुग मंडल पूजित पाद सरोज युगा कृष्णा जय जगदीश हरे जय जगदीश हरे कृष्णा जय जगदीश हरे जय गुरु मारुत मंदिर नादा जय जगदीश हरे कृष्णा जय जगदीश हरे कृष्णा जय जगदीश हरे कृष्णा जय जगदीश हरे कृष्णा जय जगदीश हरे हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे हरे राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे हरे